स्थितं मानो बदीः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वदीर्हविष्मन्तो नमसा विधेमते आरात्ते गोग्नौ टपूरुषग्ने क्षयद्वीराय सुं नमस्मे ते अस्तु रक्षा च नो अधिसदेव ब्रूयदा च न शर्म यच्छद्विबर्हाः सुये श्रुतं कर्तसदं युवानं मृगन्न भीमुपात्नुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतुर्भुनक्तु परित्वेषस्य दुर्मतिरगायोः अवस्थिरा मगवद्भ्यस्तनुष्वमीड्वस्तोकायतनयाय मृडय मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निदाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विकिरितविलोयित नमस्ते अस्तु भगवः सृगुं हेतयोऽन्यमस्पन्निव पन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव एतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वाणि तन्मसि अस्मिन् महर्तिर्नवेऽन्तरिक्षे भवादि नीलग्रीवा शितिकण्ठा शर्वादक्षमाचराः नीलग्रीवा शितिकण्ठादिवगुं रुद्रा उपक्षिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पतां पतिरक्षयायलभृदायव्युदः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्वाणि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदि चीर्दशोर्ध्वास्तेभ्यो तेनो मृडयन्त तेयं दुष्मो यश्च नो द्वेष्टितं भोजम्बे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्टियाश्च मे शुचश्च मे चमसाश्च मे ग्रावानश्च मे स्वरवश्च मौपरवाश्च मे दिशवने च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभृच्च म आदवनीयश्च म आग्नेयद्रञ्च मे विदानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे बभृतश्च मे स्वगाकारश्च मे ओम शांति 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 हर हर महादेव परिपूर्णः परिपूर्णः ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या तेषु शिवतमा शिवं बभूवते धनुः शिवा शरव्याया तव तया नो रुद्रमृडय या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवा शन्तमया गिरिशन्ताभिचाकशीः यामिषुं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्च वदामसि यथा नः सर्वमिज्जगत यक्ष्मगुं सुमना असत् अद्य वोचदधि वक्ता प्रथमो दैव्योऽभिषक् अयिगुश्च सर्वान् जम्बयन् सर्वान् स यातु धान्यः असौ यस्ताम्रो अरुणौ त बभ्रुस्सु मङ्गलः ये चेमागुं रुद्रा अभितो दुःश्रश्रिता सहस्रशो वैशागुं हेडयीमहे असौव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदिशन्नदिशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अतो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोरात्नियोर्जां
याश्च ते अस्तैषवः पराता भगवो वप अवतत्यदनुस्तगुं सहस्राक्षशतेषु ते निशीर्य शल्यानां मुखा शिवो नः सुमना भव विज्यन्दनुःकपर्दिनो विशल्यो बाणवागुमुत अनेशन्नस्येषव आबुरस्य निषङ्गतिः याते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्तमैक्ष्मया परिभुज नमस्ते अस्त्वायुधायाना तताय दिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो येतिरस्मान् वृणक्तु विश्वतः अतो विशदिस्तवारे अस्मन्निदेहितं नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां नमो नमः सस्पिञ्जराय त्विषीमते पतीनां पतये नमो नमो बब्लुषाय विव्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां सैत्यै जगतां पतये नमो नमो रुद्राय तताभिने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां हे नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिबृहस्पताय औषधीनां पतये नमो नमः उच्चैर्गो क्रन्दयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुबाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिनैषु दिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृगाभिभ्यो जिगागुंसद्भ्यो मुष्णतां तये नमो नमो सिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमो उष्णीषिणे गिरिचराय कुलञ्चानां ये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः अयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च वो नमो नमः सुभद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः दिनीभ्यो विविद्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्तृगुंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो तपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्याक्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो दिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्चिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगीयुभ्यः शृणिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः शाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीडुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः शवेचाजिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय चावस्वण्याय च नमः स्रोतस्याय च द्वीप्याय च च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगण्याय च बुद्नियाय च नमः सोभ्याय च प्रतिसर्ग्याय च नमो याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रव च नमः आशुषेणाय चाशुरताय च नमः शूराय चावबिण्डते च नमो वर्मिने च वरूतिने च नमो बिल्मिने च कवचिने च नमः च श्रुतसेनाय च नमो दुन्दुभ्याः चाहनन्याय च नमो दिष्णवे च प्रमुषाय च नमो दूताय च प्रयिताय च नमो निषङ्गिने चेषु दिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमस्त्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः उप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्र्याय च तप्याय च नमो
आत्म्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शृङ्गाय च पशुपते च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे दाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः नवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्त्याय च कूल्याय च नमः याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः शेष्म्याय च फेन्याय च नमः सिकत्याय च प्रवायाय च नमः ईरिण्याय च प्रपत्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्ते च नमो च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गग्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पर्ण्याय च पर्णषद्याय च नमो पगुरमाणाय चाभिघ्नते च नमः आकिदते च प्रकिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो भ्यो नम आनिर्हतेभ्यो नम आमी वट्केभ्यः द्रापे अंधसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणां येषां पशूनां मा भेर्मा रोमो येषां किञ्चनाममते याते रुद्रशिवा तनु शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रबरामहे मतिं यथा न श्रमसद्विपदे चतुष्पदे पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रो तनो मयस्कृते क्षयद्वीराय प्रबरामहे मतिं यथा न श्रमतो मानो महान्तमुतमानो अर्भकं मानौ उक्षन्तमुतमानौ उक्षितं मानो वदेः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीर्षः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीर्षः वीरान्मानो रुद्रभामितो वदीर्हविष्मन्तो नमसा विधेमते आरात्ते गोग्नौ तपूरुषग्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधिशदेव ब्रूयदा च न शर्म यच्छद्विबर्हाः सुवेश्रुतं गर्तसदं युवानं मृगन्न भीमुपत्नुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिनो रुद्रस्य हेतुर्भुनक्तु परित्वेषस्य दुर्मतिरगायोः अवस्थिरा मगवद्भ्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडय मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निदाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्पन्निव पन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव एतयः तासामीशानो भगवः पराचीनामुखाकृते सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वाणि तन्मसि अस्मिन्महर्त्यर्नवेऽन्तरिक्षे भवा अधि नीलग्रीवा श्रुतिकण्ठा शर्वादक्षमाचराः नीलग्रीवा श्रुतिकण्ठा दिवगुं रुद्रा उपक्षिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पतां पतिरक्षयाैलभृदा यव्युदः ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्वाणि तन्मसि ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशो वास्तेभ्यो नमस्ते नो मृडयन्ति तेयं दिष्मो यश्च नो द्वेष्टितं भोजम्बे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्त च मे स्ताम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे वृतञ्च मे होरात्र्योर्वृष्ट्या बुदन्तदन्तरे च मे यज्ञेन कल्पेताम् ओम शांति शांति शांति।
हर हर महादेव परिपूर्णः परिपूर्णः ॐ ईशान सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् परमेश्वर स्वामिने नमः महादेवादिभ्यो नमो नमः अपराध क्षमापणार्थं सर्वमङ्गलप्राप्त्यर्थं सर्वमङ्गलं दीपं दर्शयामि समनीयं समर्पयामि सगरेण रक्षान्धारयामि ॐ हरा ॐ हरा ॐ हरा ॐ अनेन नववारुद्राध्यायजपेन भगवान् सर्वात्मकः देवदेव सुप्रीतः सुप्रसन्नो वरदो भवतु ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवौतो तैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः या तैषु शिवतमा शिवं बभूवते धनुः शिवा शरव्याय तव तया नो रुद्रमृडय या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवा शन्तमया गिरिशन्ताभिचाकशीः यामिषुं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्चा वदामसि यथा नः सर्वमिज्जगत यक्ष्मगुं सुमना असत् अद्य वोचदधिवक्ता प्रथमो देव्योऽभिषक् अयिगुश्च सर्वान् जम्बयन् सर्वान् स यातु धान्यः असौ यस्ताम्रो अरुणौ त बभ्रुस्सु मङ्गलः ये चेमागुं रुद्रा अभितो दुक्षुश्रुता सहस्रशो वैशागुं एडयीमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदिशन्नदिशन्नुदहाद्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अतो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोरात्नियोर्ज्यां यास्यते अस्तैषवः पराता भगवो वप अवतत्यदनुस्तगुं सहस्राक्षशतेषु दे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विज्यन्तनुःकपर्दिनो विशल्यो बाणवागुमुत शेषव आभुरस्य निषङ्गतिः याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधाय नातताय विष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अतो ईषदस्तवारे अस्मन्निदेहितं नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां ते नमो नमः सस्मिञ्जराय त्विषीमते पतीनां ते नमो नमो बब्लुषाय विव्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिपुरस्कृताय औषधीनां प्रकृतानां पतये नमो नमः उष्णीषिने गिरिचराय कुलञ्चानां पतये नमो नमः मद्भ्यो धन्वाभिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः यच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो असीनेभ्यः शयानेभ्यश्च वो नमो नमः सबद्भ्यो ग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविड्यन्तेभ्यश्च वो नमो नमो गणाभ्यस्सृगं हतेभ्यश्च वो नमो नमो गृत्सेभ्यो च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो
भ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः एभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्चिष्टेभ्यो निषादेभ्यश्च वो नमो नमैषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगीयुभ्यश्च वो नमो नमः श्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च दिगण्टाय च नमः वर्धिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो अष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः चाजिराय च नमः शीघ्र्याय च शीभ्याय च नमः याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः श्लोक्याय चावसा च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय चावबिण्डते च नमो वर्मिने च वरूतिने च नमो ने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याः चाहनन्याय च नमो विष्णवे च प्रमुषाय च नमो दूताय च प्रयिताय च नमो निषङ्गिने मते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः याय च नीप्याय च नमः सूध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय श्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्र्याय च तप्याय च नमो वात्म्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कर च नमः शिवाय च शिवतराय च नमस्तीर्त्याय च कूल्याय च नमः याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च याय च नमः शश्व्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः ईरिन्याय च प्रपत्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्ते च नमो गोष्ठ्याय च गृह्याय च नमस्त्याय च गेख्याय च नमः काट्याय च गग्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसभ्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो य चोलप्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पगुरमाणाय चाभिघ्नते च नमः आकिदते च प्रकिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो निर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणां येषां पशूनां मा भेर्मा रोमो येषां किञ्चनाममते याते रुद्रशिवा तनु शिवा विश्वाह भेषजे शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् उडानो रुद्रो तनो मयस्कृते क्षयद्भीराय नमसा विधेमते यच्छन् च योश्च मनुरायजे पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानौक्षन्तमुतमानौक्षितं मानो वदीः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीर्षः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषुरीर्षः वीरान्मानो रुद्रभामितो वदीर्हविष्मन्तो नमसा विधेमते आरात्ते गोग्नौ तपूरुषग्ने क्षयद्वीराय सुं नमस्मेते अस्तु अधि च देव ब्रूयदा च न शर्म यच्च द्विबर्हाः
स्वेश्रुतं कर्तसदं युवान मृगन्न भीमोपत्नुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतुर्भुनक्तु परित्वेषस्य दुर्मतिरगायोः अवस्थिरा मघवद्भ्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडय मेडुष्टम शिवतम शिवो न सुमना भव परमे वृक्ष आयुधन्निदाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विकिरिद विलोयित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्पन्निव पन्तुताः सहस्राणि सहस्रदा बाहुवोस्तव एतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वाणि तन्मसि अस्मिन् महर्त्यर्नवेन्तरिक्षे भवा अधि नीलग्रीवा श्रुतिकण्ठा शर्वादक्षमाचराः नीलग्रीवा श्रुतिकण्ठा दिवगुं रुद्रा उपक्षिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पताम्पति रक्षयायिलभृदा यव्युदः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिनः य एतावन्तश्च भूयागुंश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्वाणि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं तो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदि दशोद्वास्तेभ्यो नमस्ते नो मृडयन्ति तेयं दिष्मो यश्च नो द्वेष्टितं वो जम्बे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् गर्भाश्च मे वत्साश्च मे त्रैविश्च मे त्रैवी च मे दित्यवाच्च मे दित्यौही च मे चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे पष्टवाच्च मे वशश्च मे ऋषभश्च मे वेहञ्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम पानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतागुश्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् ओम शांति शांति शांति। हर नमः पार्वती पते हर हर महादेवा परिपूर्णः परिपूर्णः ओम अधिराजाय प्रसज्ञ साहिने नमो वयं वै श्रवणाय कूर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। परिवार श्री सांब परमेश्वर स्वामिने नमः। दिव्यो नमो नमः। समस्तापराध क्षमापणार्थं सर्वमङ्गलप्राप्त्यर्थं सर्वमङ्गलदीपं सन्दर्शयामि आचमनीयं समर्पयामि सगरेण रक्षान् धारयामि। ॐ हरा ॐ हरा ॐ हरा। अनेन दशमोऽध्यायजपेन भगवान् सर्वात्मकः योद्भव रुद्र सुप्रीत सुप्रसन्नो वरदो भवतु। ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवौतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। या तैषु शिवतमा शिवं बभूवते धनुः शिवा शरव्याया तव तया नो रुद्रमृडय या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनु शन्तमया गिरिशन्ताभिचाकशीः गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगत यक्ष्मगुं सुमना असत् अद्य वोचदधिवक्ता प्रथमो दैव्योऽभिषक् अयि गुश्च सर्वान् जम्बयन् सर्वान् शयातु धान्यः असौ यस्ताम्रो अरुणौ त बभ्रुस्सु मङ्गलः ये चेमागुं रुद्रा अभितो दक्षश्रुता सहस्रशो वैशागुं एडयीमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः
नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अतो ये अस्य सत्पानोऽहं तेभ्यो करन्नमः प्रमुञ्च दन्वनस्तमुभयोरात्नीयोर्जां यास्यते अस्तैषवः पराता भगवो वप अवतत्यदनुस्तगुं सहस्राक्षशतेषु दे निशीर्य शल्यानां मुखा शिवो न सुमना भव विज्यन्तनुःकपर्दिनो विशल्यो बाणवागुमुत निषन्नस्येषव आबुरस्य निषङ्गतिः याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमैक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय विष्णवे मुदाभ्यामुतते नमो बाहुभ्यां तव दन्वने परिते दन्वनो हेतिरस्मान् वृणक्तु विश्वतः अतो विशुधिस्तवारे अस्मन्निदेहितं नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां अस्मिञ्जराय तुषीमते पतीनां पतये नमो नमो बब्लुषाय विव्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां हे नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्रायातताविने क्षेत्राणां हे नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजा नां पतये नमो नमो भुवन्तये वारिवृस्कृतायौषधीनां पतये नमो नमः चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुबाय निषङ्गिने हेनानां पतये नमो नमो निषङ्गिनै श्रुतिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते नूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृगाभिभ्यो जिगागुंसभ्यो मुष्णतां सिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलिञ्चानां ये नमो नमः इषुमद्भ्यो धन्वाभिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वभद्भ्यो ग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च व्याधिनीभ्यो विविड्यन्तेभ्यश्च वो नमो नमो उगणाभ्यसृगं हतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो तपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लके वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रतपतिभ्यश्च वो नमो नमः सेना यस्सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कर्मारेभ्यश्च वो नमो नमः पुञ्चिष्टेभ्यो निषादेभ्यश्च वो नमो इषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगीयोभ्यः शुनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपते च नमो नग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिभिष्टा मो मीडुष्टमाय चेषुमते च नमो स्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथम नमः आशवे चाजिराय च नमः शीघ्र्याय च शीभ्याय च नमः याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रति नमः आशुषेनाय चाशुरताय च नमः शूराय चावबिण्डते च नमो वर्मिने च वरूतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसे च नमो दुन्दुभ्याः चाहनन्याय च नमो विष्णवे च प्रमुषाय च नमो दूताय च प्रयिताय च नमो निषङ्गिने च श्रुतिमते च नमस्ति शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः
सरस्याय च नमो नाध्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्म्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदा मूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो मस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्काय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च नमः शश्व्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः ईरण्याय च प्रपत्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्ते च नमो श्याय च गृह्याय च नमः स्तल्प्याय च गेख्याय च नमः काट्याय च गग्वरेष्टाय च नमो हृदयाय च निवेश्याय च नमः वागुंसभ्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो य चोलप्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पगुरमानाय चाभिघ्नते च नमः किदते च प्रकिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः स्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां मा भेर्मा रोमो येषां किञ्चनाममत या ते रुद्रशिवा तनु शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रबरामहे मतिं यथा न श्रमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनो मयस्कृते क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुरायजे पिदा तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानौक्षन्तमुतमानौक्षितं नो वदेः पितरं मोत मातरं प्रियामाणस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो घोषमाणो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वदीर्हविष्मन्तो नमसा विधेमते आरात्ते गोग्नौ तपुरुषग्ने क्षयद्वीराय सुं नमस्मेते अस्तु रक्षा च नो अधिशदेव ब्रूयदा च नः शर्म यच्चद्विबर्हाः सुविश्रुतं युवानं मृगन्न भीममुपात्नुमुग्रं राजरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः वरिणो रुद्रस्य हेतुर्वुनक्तु परित्वेषस्य दुर्मतिरगायोः अवस्थिरा मगवद्भ्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडय मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निदाय कृत्तिम्बसा न आचर पिनाकं बिभ्रदागहि विकिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्पन्निवपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव एतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वाणि तन्मसे अस्मिन् महर्त्यर्नवेऽन्तरिक्षे भवा अधि नीलग्रीवा श्रुतिकण्ठा शर्वा अदक्षमाचराः नीलग्रीवा श्रुतिकण्ठा दिवगुं रुद्रा उपक्षिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पदाम्बधिरक्षयाैलमृदा यव्युदः तानि प्रचरन्ति सृकावन्तो निषङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्वाणि तन्मसे नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषभस्तेभ्यो प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदिचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्ति तेयं दुष्मो नो द्वेष्टितं भोजम्बे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्
एका च मे तिस्र च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे दश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुर्षश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे त्रिगुंषच्च मे षट्त्रिगुंषच्च मे चत्वारिगुंषच्च मे चतुश्चत्वारिगुंषच्च मे अष्टाचत्वारिगुंषच्च मे अजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यष्णियश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च बहुर्मनुर्यज्ञनेर्बृहस्पतिरुक्ता मदानि शगुंसि सिद्विश्वे देवासूक्तवाचः पृथिवीमातर्मा माहि गुंसेर् श्ये मधुजनिष्ये मधुमक्ष्यामि मधुमदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्यां क्षेभ्यस्तं मा देवा अवन्तु शोभायै पितरो नुमदन्तु ॐ शान्तिः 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 हर हर महादेवा परिपूर्णः परिपूर्णः समायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुग अग्निर्विभ्राष्टिवसनः वायुश्वेतसिकदृगः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्यो गुं सुब्रह्मण्यो गुं सुब्रह्मण्यो